वंदे पन्नगभूषणं मृगधरं वंदे पशूनां पतिं वंदे सूर्यशशांकवहनिनयनं वंदे मुकुंदप्रियं वंदे भक्तजनाश्रयं च वरदं वंदे शिवं शंकरं आत्मा त्वं गिरिजामति सहचरा प्राण शरीरं गृहं इसके बाद क्या करना है जाते विषयोपभोग रचना निद्रा समाधि स्थिति संचार पदयो प्रदक्षिण विधि स्तोत्राणि सर्वागिरो यद्यत् कर्म करोमि तत्तदखिलं संभो तवाराधनम्। गुरुन प्रणम्य पितरौ च प्रणम्य। महदिदं प्रमोदस्थानम् अस्माकं परमं भागधेयं यत् अद्य पुनः काव्य कल्लोलिन्याः षष्ठः कल्लोलः जायमानो वर्तते। यथा वयं जानीमः एव यत् कवि समवायस्य अस्य अध्यक्षः अस्माकं गुरवः संपूर्णानंद संस्कृत विश्वविद्यालयस्य मान्याः कुलपतयः श्रीमन्तः प्रोफेसर राजाराम शुक्ल महोदयः वर्तन्ते। अस्याः कल्लोलिन्याः संरक्षकाः श्रीमन्तः श्री रामचंद्र भट्ट महोदयः अधिमंचं विराजमानः वर्तन्ते। आयोजितः अस्ति अयं कवि समवायः संपूर्णानंद संस्कृत विश्वविद्यालयस्य तथा च भारतीय शिक्षण मंडल गुरुकुल प्रकल्पस्य संयुक्त तत्वावधाने। अतः अहम् सभाध्यक्षाणां गुरुवर्याणां संपूर्णानंद संस्कृत विश्वविद्यालयस्य कुलपतिवर्याणां श्रीमतां शुक्ल महोदयानां गुरुवर्याणां हार्दं स्वागताभिनन्दनं व्याहरामि अहम्। अथ च संरक्षकाणां स्वामी विवेकानंद योग विश्वविद्यालयस्य कुलपतिचराणां श्रीमतां श्री रामचंद्र भट्ट महोदयानां हृदयेन स्वागताभिनन्दनं व्याहरामि। अत्र पंच कवयः समुपस्थिताः वर्तन्ते अस्मिन् कल्लोले। तत्र सन्ति मान्याः श्री हेमचंद्र बेलवाल महोदयः हिमांशु उपनामानः इमे संस्कृताध्यापकाः वर्तन्ते राजकीय उत्तर माध्यमिक विद्यालय मुवानी पिथौरागढ़ उत्तराखंडे। एतेषां कविवर्याणां स्वागताभिनन्दनं व्याहरामि। एवं च द्वितीय कवि रूपेण अत्र समुपस्थिताः वर्तन्ते डॉक्टर प्रकाशचंद्र पंत महोदयः इमे मित्राणि शिक्षा शास्त्र विभागे उत्तराखंड संस्कृत विश्वविद्यालये हरिद्वारे इमे सहायकाचार्याः वर्तन्ते। एतेषां स्वागताभिनन्दनं कार्यक्रमे अस्मिन्। एवं च कुमारी योगिता छत्रे महोदया सहायक प्राध्यापिका अमृता विश्वविद्यापीठम बेंगलुरु इमाः उपस्थिताः सन्ति। उत्तमाः कवयित्र्यः इमाः सन्ति। एतासां स्वागताभिनन्दनम्। अथ च श्री सूर्य हेब्बार महोदयाः समुपस्थिताः वर्तन्ते परियोजना सहायकाः इमे सन्ति संस्कृत भारती मध्ये बेंगलुरु नगरे। एतेषामपि हार्दं स्वागताभिनन्दनं व्याहरामि। एवमेव डॉक्टर धनंजय मिश्र महोदयाः इमे प्राचार्याः सन्ति श्रीमाता वैष्णो देवी स्नातक गुरुकुलं जम्मू काश्मीरे। एतेषाम् अमीषां
सुधीनाम कवीनाम वर्तते अत्र स्वागताभिनंदनम्। अन्य ये अत्र समुपस्थिता सन्ति पूर्व कवयः डॉक्टर शशिकांत तिवारी महोदया, इमे सद्यः महर्षि वाल्मीकि संस्कृत विश्वविद्यालये नियुक्ता सन्ति। वर्धापनानि एतेभ्यः स्वागतं च भवतां शशिकांत वर्याणाम् अनुजानम्। डॉक्टर प्रवीण उपाध्याय महोदया उपस्थिता सन्ति, एतेषामपि स्वागताभिनन्दनं व्याहरामि। परंपरानुसारं वैदिकं मंगलं आचरितुं अहं मित्रमणिं डॉक्टर विजय कुमार शर्माणं सादरं आकारयामि वैदिक मंगलाचरणाय। ॐ यश्चन्दसा मृषभो विश्वरूपः छन्दोभ्योऽध्यमृतात् सम्बभूव समेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारणो भूयासं शरीरं मे विचर्षणम् जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविश्रुवं ब्रह्मणः कोशोऽसि मेधया पिहितः श्रुतं मे गोपाय। ॐ आभित्वा शूरनो नुमो धेनव ईशानमस्य जगतः सुवार्द्रीशाम् संस्कृत विद्यापीठीय प्राध्यापकम् अनुजम् श्रीमन्तम् डॉक्टर प्रांगेश मिश्र महोदयम् सादरम् आकारयामि पौराणिक मंगलाचरणाय। यो हन्तः यमम यमिमा प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरः स्वधाम्ना अन्याश्च हस्तचरणश्रवणापगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यं
वंशी विभूषित करुण बिंबफलाधरोष्ठा पूर्णेन्दु सुंदर मुखादर विंद नेत्रात् कृष्णात् परम किमपि तत्त्वमहं न जाने कृष्णात् परम किमपि तत्त्वमहं न जाने। अस्तु, कार्यक्रमे केंद्रीय संस्कृत विश्वविद्यालय सहायक अध्यापक डॉक्टर भूपेंद्र ओझा महोदय अत्र इमाम काव्य कल्लोलिनीं श्रोतुं समुपस्थिता सन्ति। भवतां हार्दं स्वागताभिनंदन। अथ च अस्माकं गुरुवः श्री राम शंकर सांगवेद विद्यापीठ कोडरापुपया संत कबीर नगरे प्राचार्याः सन्ति अस्माकं गुरुवर्याणां श्रीमतां हरिप्रसाद सिंह वर्याणां स्वागताभिनंदनं वर्तते। अयम षष्ठः कल्लोलः वर्तते। प्रतिमासं जायमाना इयं काव्यकल्लोलिनी कीदृशी इति पद्येन एकेन अहं वच्मि। यथा स्नेहाधीना तनय मनवेच्छा सुजननी, काचित् माता स्वीयं पुत्रं यदा नविलोकयति खेलन परम तादृशं पुत्रं तर्हि सा कीदृशी भवति, कथं स्वीयं पुत्रं आह्वयति। यथा माता आह्वयति तथैव इयं काव्यकल्लोलिनी अपि पुत्ररूपं कविम् अत्र आकारयति। एतद् भावम् अधिकृत्य पद्यम् इदं प्रस्तौमि। यथा स्नेहाधीना तनय मनवेच्छा सुजननी, बचो भिर्वात्सल्या कुलगतिमती खेलन परम, तथा स्नेहारक्ता पुलकित रवाचारुचरणा, कविं कल्लोलै स्वैर मधुर मधुरस भरैराह्वयति तम्। कविं कल्लोलै स्वैर मधुरस भरैराह्वयति तम्। इदानीं अहम् राजकीय उत्तर माध्यमिक विद्यालय अध्यापकं श्रीमंतं हेमचंद्र बेलवाल महोदयं सादरं आकारयामि। पद्येन एकेन आद्यः अयं कविः। उत्तराखंड पुंडे पिथौरागढ़े राजकीये मुवानिस्थ विद्यालये संस्कृताध्यापको हेमचंद्र कविः बेलवालो हिमांशु स आहूयते। मान्यः श्री हेमचंद्र बेलवाल महोदय काव्य पाठाय सादरं प्रार्थ्यते। सादरं नमामि। उत्तराखंडतः अहं हेमचंद्र बेलवालः। आदरणीयाः कुलपतयः शुक्लमहोदयाः विराजन्ते, गुरुकल्पाः तान् प्रणमामि। नेके शुकवयः मित्राणि अपि अत्र सन्ति, सादरं प्रणमामि। काव्य कल्लोलिनी इति उपक्रमे षष्ठः अयं कल्लोलः, अत्र अहमपि आहूतः। विशेषतः पद्य पुष्पेण आहूतः इति प्रमोदते मे मनः। सम्प्रति एकां
गीतिकां बाल कविता स्वरूपं स्थापयामि श्रुण्वन्तु रक्षसि सकलं संसारं यच्छसि सुखानि सर्वदा जगज्जननि जनपालिके भगवति नमो नमस्ते भगवति नमो नमस्ते भक्ति भावना पूरिताः त्वां भजन्ते समे जनाः जगज्जननि जनपूजिते भगवति नमो नमस्ते भगवति नमो नमस्ते सुंदर नमस्ते जपन्ति सेवन्ते त्वां सदा हे कामदे जगज्जननि जनसेविते भगवति नमो नमस्ते भगवति नमो नमस्ते कृपा त्वदीया विश्रुता करोति जीवन कल्याणं जगज्जननि भुवि विश्रुते भगवति नमो नमस्ते भगवति नमो नमस्ते देह मध्यमतिं सन्मार्गं मे कुरु कल्याणं संततं जगज्जननि सुकारिके भगवति नमो नमस्ते जगज्जननि सुखकारिके भगवति नमो नमस्ते देवी समाराध्य अहम् पुनः एकं बालकाव्यं प्रस्तोतुम् इच्छामि जी जी स्वागतं भवताम् शीर्षकम् अस्ति मम माता जागर्ति प्रत्युषेषा दिने करोति न विश्रामम् सदैव निज कार्ये लग्ना सुखयति लोकम् माता सुखयति लोकम् माता जागर्ति प्रत्युषेषा दिने करोति न विश्रामम् सदैव निज कार्ये लग्ना सुखयति लोकम् माता सुखयति लोकम् माता अल्पाहारं प्रातः काले पचति मदर्थं माता सायं दत्त्वा सर्वेभ्यो गेहं शुध्यति मम माता गेहं शुध्यति मम माता करोति गृहकार्यं सर्वं वस्त्रं क्षालयते मम सा गृहसम्पन्नं वर्धयते कुशला गृहिणी मम माता कुशला गृहिणी मम माता साधु सोढ्वा नित्यं दुःखानि सुखानि यच्छति सर्वेभ्यः वृद्धजनानां सेवां कृत्वा सदा प्रसन्ना मम माता सदा प्रसन्ना मम माता पुनः श्रेष्ठचरित्रा शीताशा बुद्धिमती सा सरस्वती मां पाठयति निरन्तरम् कष्टहारिणी मम माता कष्टहारिणी मम माता जागर्ति प्रत्युषेषा दिने करोति न विश्रामं सदैव निज कार्ये लग्ना सुखयति लोकं मम माता सुखयति लोकं मम माता सुखयति लोकं मम माता अयि कवयः गुरवः
आशा से यद समय एतावान मत कृते स्यात्, पुनः से यदि काल अस्ति तर्हि किमपि अन्यत् अभी श्रावयितुम् इच्छामि। जी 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 अन्य भी सन्ति यथा आदिश्यते। उत्तमा प्रस्तुति। जी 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 उत्तमा प्रस्तुति। अन्य भी सन्ति आम हाँ किम अन्य भी सन्ति काव्यम आम अन्य सामकृते और आम नमस्कार है। जी जी उत्तम प्रस्तुति कियत् सुंदरम नमस्कार कियत् सुंदरम प्रतिपादितम भवता अपूर्वम काव्यम नमस्कार नमस्कार धन्यवाद। इयम काव्यकल्लोलिनी अपि काचित् लघ्वी बालिका इव यथा लघ्वी बालिका पितुः करौ धृत्वा चलंती सर्वान् आह्लादयति तथैव इयम् काव्यकल्लोलिनी अपि वर्तते। इयम् विदुषां करौ धृत्वा यान्ति सर्वान् मोदयति। सुता काचिल्लघ्वी जनक करुणार्द्रं भुजयुगम् गृहीत्वा धावन्ती सुखयति गृहस्थाननुदिनम् तथैवेयं पद्यांगुलिभिरिह काव्यज्ञविदुषां पद्यांगुलिभिः तथैवेयं पद्यांगुलिभिरिह काव्यज्ञविदुषां करौ धृत्वा यान्ति परम रसिकान्तोषयति। इदानीं अत्र डॉक्टर प्रकाश चंद्र पंत महोदय समुपस्थिताः वर्तन्ते। इमे उत्तराखंड संस्कृत विश्वविद्यालये शिक्षा शास्त्र विभागे प्राध्यापकाः सन्ति। इमे मे मित्राणि सन्ति। इमान् पद्येन एकेन आकारया विश्रुते संस्कृते विश्वविद्यालये उत्तराखंड के संस्थिते अध्यापकः भारती सेवकः सप्रकाशोधुना पंतनामा कभी प्रार्थ्यते सादरम्। श्रीमन्तः डॉक्टर प्रकाश चंद्र पंत महोदयः सादरं प्रार्थ्यन्ते काव्य पाठाय। सन्ति वा? नैव दृश्यन्ते अत्र। एवं कुमारी योगिता छत्रे महोदया अत्र समुपस्थिता वर्तते। इयं भगिनी सहायक प्राध्यापिका अमृता विश्वविद्यापीठे बेंगलुरु स्थे इयं वर्तते। इमां भगिनीं सादरम् आकारयामि पद्येन एकेन विश्वविद्याख्य पीठे अमृता नामके द्यापिका स्वीय वैदुष्य संपूजिता काव्य गंगा प्रवाहाय विद्वद्गणे प्रार्थ्यते योगिता काव्य पाठाय सा। कुमारी योगिता छत्री महोदया। सर्वेभ्यः सादरं नमस्काराः। अंतराय तिमिरोप शांतये शांत पावनम अचिंत्य वैभवम तन्नरं वपुषि कुंजरं मुखे मन्महे किमपि तुंदिलं महः। अस्याः कविसंगोष्ठ्याः अध्यक्षान् कुलपतिवर्यान् आचार्यान् राजाराम शुक्लवर्यान् सादरं प्रणमामि। तथैव आचार्याः रामचन्द्रभट्टवर्याः अत्र सन्ति, तानपि सादरं वन्दे। तथा च अस्याः संगोष्ठ्याः ये संयोजकाः सन्ति तानपि प्रणमामि। अन्येपि गुरवः ज्येष्ठाः प्राध्यापकाः तथा च सुकवयः अत्र ये वर्तन्ते तान् सादरं वन्दे। साम्प्रतं
अत्र कविसंगोष्ठ्यां काव्यकल्लोलिन्यां मम योजनं कथम् अभवत् इति विषये एकं पद्यं वक्तुम् इच्छामि। अयोग्यतायां सत्यमपि मम योजनं कथम् अभवत् इति। कविपुष्पसञ्चय कृतासु मालिका परिपूजनाय विदुषां समीक्ष्यते न विरोधि शुष्ककुसुमस्य योजनं मम दृष्टिवारणपरं सहेतुकम्। एषा काचित् माला कविपुष्पसञ्चययुता वर्तते, सा च विदुषां परिपूजनाय कृता इति मया समीक्ष्यते, किन्तु मम शुष्ककुसुमस्य तत्र योजनं न विरोधि। कथं तत् इति चेत् तत् दृष्टिवारणपरं सहेतुकमेव कृतमस्ति इति। यथा दृष्टिवारणाय कज्जललेपनं क्रियते, तद्वत् एतस्यां मालायां शुष्ककुसुमस्य योजनं कृतमस्ति इति भावः। साम्प्रतं देव्याः सरस्वत्याः स्तुतिपरं किञ्चन पद्यं वक्तुम् इच्छामि। धन्यवादः। कृत्वा दोषशतं न वेद्मि परमां दुर्वृत्तिमप्रज्ञया मातर्नापि गुणान् त्वदेकशरणान् ग्रथ्नामि वाङ्मालया यत्वेतामितप्रवाहसलिलां धत्से घृणाह्रादिनीं तां मन्ये जननी स्वभावसहजां चित्रं न विश्वेश्वरे। हे विश्वेश्वरी मातः, अहम् अप्रज्ञया त्रैकालिकज्ञानस्य अभावेन दोषशतं करोमि, नापि त्वद्गुणान् वाङ्मालया ग्रह्णामि, तथापि त्वं घृणाह्रादिनीं धत्से, अनुकम्पा नदीं धत्से, तद् नैव चित्रमस्ति, यतोहि त्वं मम जननी असि, अतः जननी स्वभावसहजाम् अनुकम्पां त्वं मयि धत्से इति भावः। साम्प्रतं गुरुविषयकं किञ्चन पद्यं वदामि, तोटक छन्दसा। न सुलोचनतापि विना प्रभया क्षमते विषयावगमं सुकरं गुरुरात्मवतामवबोधरविः प्रकटीकुरुतेखिल शास्त्रनिधिम्। यथा प्रभया विना सुलोचनता अस्ति चेदपि कोऽपि लाभः नास्ति। आधुनिकं विज्ञानमपि वदति यदि प्रकाशः न स्यात् तर्हि सुलोचनता अस्ति चेदपि विषयः द्रष्टुं न शक्यते, अवगन्तुं न शक्यते। तद्वदेव ये आत्मवन्तः सन्ति, आत्मदृष्टिवन्तः सन्ति, तेषां कृते गुरुः रविरेव अस्ति। न केवलं सामान्यः प्रकाशः, अपि तु सः सूर्यः इव अस्ति, यः अखिलशास्त्रनिधिं प्रकटीकुरुते इति भावः। इदानीं वर्षर्तु विषयकानि कानिचन पद्यानि, मुक्तकानि एव सन्ति, तानि वक्तुमिच्छामि। वर्षर्तु वर्णनं। अहो मनोज्ञं कुलमद्य बर्हिणां समुल्लसन्नृत्यकलाभिभूषितं वर्षर्तु सौख्यं नितरां समीक्ष्ययत् स्वयं समेषां हृदयान्यचोरयत्। व्याख्यानं न करोमि। ध्रुवं पृथिव्यां पततीव पुष्करं तडित् पताकेव विभाति निर्मिता धाराधरोत्थो निनदश्च मार्दलः कथं समग्रं विशिनष्टि वर्षणम्। ततः पलाशवर्णान्वितमेदिनी नवं बिभर्ति रत्नावलिवस्त्रभूषणं। मेदिनी पलाशवर्णान्विता वर्तते, सा च रत्नावलिवस्त्रभूषणं धृतवती अस्ति, बिभर्ति। सा च कथमस्ति इति चेत् घनागमेन आप्तसुखा प्रियेव सा, यथा काचित् प्रिया घनागमेन आप्तसुखा भवति तद्वत् सा अस्ति। समुत्सुकं किं न करोति मानसं, सर्वेषां मानसं किं सा समुत्सुकं न करोति इति भावः। ततः कदाचिदिन्द्रायुधभूषिताम्बरं कदाचिदालोकपथे न भास्करः यथेच्छकौतूहलपूर्णवर्तनम् आश्चर्यभावं प्रकरोति चेतसः। प्रयाति मन्दं सलिलेषु मारुतः स्मरेण बुद्ध्येषु बलेन योजितः। स्मरेण बुद्ध्या एव सः योजितः अस्ति मारुतः इति।
विधाय कंपम हृदयेषु कामिनां मुहुर्मुहु स्मारयति प्रिया मुखम् इति वर्षर्तु वर्णानपरं पद्यपञ्चकं। यदि समयः स्यात् तर्हि इतोपि मुक्तकानि वक्तुम् इच्छामि। वदन्तु। सीतायाः भावः अत्र अधुना पद्येन उच्यते। सीता यदा लङ्कायाम् आसीत् तदा तस्याः भावः कथं स्यात् इति। विरहिणी सा सीता, तस्याः भावः चिन्ता चित्तं दहति नितरां जीवितं नैव हन्यात् कान्तालोकं स्पृहयति मतिर्वास्तवं नापि वेत्ति भावोद्वेगस्रवति सततं नेत्रसिन्धोरशेषः गाढं रामो जनकतनया विस्मृतिं किं विभर्ति। सीता चिन्तयति किं रामः जनकतनया विस्मृतिं विभर्ति, किं सः मां विस्मृतवान् अस्ति। चिन्ता मम चित्तं दहति तथापि जीवितं न हन्ति। मम चित्तं कान्तस्य आलोकं स्पृहयति किन्तु मतिः वास्तवं किमस्ति इति न वेत्ति, न जानाति। किञ्च नेत्रसिन्धोः नेत्रनद्याः अशेषं भावोद्वेगः स्रवति, अहं चिन्तयामि रामः प्रायः मां विस्मृतवान् अस्ति इति। किञ्च रामसीतयोः विवाहकौतुकविषये किञ्चन पद्यम्, उपान्तिमं पद्यम्। पत्युः प्रीतिमवाप्नुहीति वदतो ज्येष्ठान्नमन्ति शुभे। ज्येष्ठाः सर्वेपि रामसीतयोः विवाहे वर्तन्ते, ते आशीर्वादं यच्छन्तः सन्ति। पत्युः प्रीतिमवाप्नुहि इत्येवं रूपेण आशीर्वादः दीयते सीतायाः कृते। तदा तान् नमन्ति सा कल्याणी जनकात्मजा नतमुखा वैवाहिके कौतुके। नतमुखा इति स्वाङ्गाच्चोपसर्जनाद् संयोगोपधादिति, नतमुखा नतमुखी नतमुखी उभयमपि भवितुमर्हति इति हेतुना कृतम्। प्रीतेर्वर्त्मनवीनसौख्यदमिति स्वान्तप्रसादान्वितो रामो दाशरथिश्च पातु नितराम् आभूषणैर्भूषितः। प्रीतेः वर्त्मनवीनसौख्यदमिति चिन्तयन् रामः अस्ति स्वान्तप्रसादान्वितः। सीता च स्वस्य विवाहकौतुके नमन्ती वर्तते। तादृशौ तौ उभावपि अस्माकं रक्षणं कुर्वन्तु इति भावः। ततः अन्तिमम् एकं पद्यं रुक्मिणी रुक्मिण्याः पत्रविषयकं। प्रायः रुक्मिणी एव प्रथमा स्यात् जगति तले या प्रेमपत्रं लिखितवती स्वस्य प्रियकराय। तदा पत्रलेखनसमये तस्याः भावः कथं स्याद् इति चिन्तनम्। स्मारं स्मारं शशिकिरणजां कौमुदीं यामिनीनां। शशिकिरणजा कौमुदी भवति यामिनीषु। तदा रुक्मिणी सर्वदा जागरिता भवति, श्रीकृष्णस्य चिन्तने सर्वदा एव तस्याः जागरणं भवति। तदा एषा कौमुदी एव तस्याः सहचरी भवति इति भावः। स्मारं स्मारं पुनः पुनः स्मरन्ती सा शशिकिरणजां कौमुदीं यामिनीनां जागर्यायां खलु सहचरीं। तस्याः जागर्यायां सा एव तस्याः सहचरी। माधवैकाग्रचित्ता रुक्मिणी। कामं कामार्पितमतिरियं रुक्मिणी लेखनार्थं। नूनमेव एषा कामार्पितमतिः रुक्मिणी। कामं कामार्पितमतिरियं रुक्मिणी लेखनार्थं। पत्रस्यान्तःकरणसहजं शब्दपुष्पं चिनोति। पत्रस्य लेखनार्थम् अन्तःकरणसहजं शब्दपुष्पं रुक्मिणी चिनोति इति अत्र भावः। धन्यवादाः। अत्र काव्यप्रस्तुतिकरणाय मह्यम् अवसरं दत्तवन्तः इत्यतः अहं सादरं धन्यवादान् वक्तुम् इच्छामि। तथा च अत्र आचार्यान् रामकृष्णपेजट्टायवर्यान् अपि स्मर्तुम् इच्छामि। ये खलु सर्वदा मातृभ्रातृवात्सल्येन अहं यत्किमपि बालमतितः लिखामि तस्य कृते प्रेरणां यच्छन्ति इति। एतावदुक्त्वा सर्वान् ज्येष्ठान् पुनरपि प्रणम्य विरमामि। धन्यवादः।
उत्तमं लिखति भवती हृद्यं पद्यम्। इदानीं अहम् श्री सूर्य हेब्बारं कविं सादरं आकारयामि। इमे परियोजना सहायकाः वर्तन्ते संस्कृत भारत्यां बेंगलुरु नगरे। पद्येन एकेन इमं कविं आकारयामि। श्रावं श्रावमहो यदीय कवितां तृप्तिं मनो यातिनो श्रावं श्रावमहो यदीय कवितां तृप्तिं मनो यातिनो योऽस्मिन् संस्कृत भारती बुधगणे सेवा प्रचारे रतः। बेंगलुरु नगरात् स्वकीय कवितां प्रस्तोतुकामं चतम् मध्ये गोष्ठी समाह्वयामि सुकविं श्री सूर्य हे बारकम्। बहुत सुंदरम सुंदर। धन्यवाद श्री सूर्य हे बार महोदय। सादरं प्रार्थ्यन्ते काव्य पाठाय। धन्यवादाः। ज्येष्ठान् नत्वा अन्याश्च प्रणम्य मम पद्यानि प्रस्तौमि। अहं चित्रबन्धं रचितवान् अस्मि, अतः यदि स्क्रीन् शेर् कर्तुम् अवसरः दीयते अथवा मां को-होस्ट् वा कुर्वन्ति चेत् अहं तद् शेर् कर्तुं शक्नोमि। पूर्वं सूचना दत्ता आसीत्? आम् दत्ता आसीत्, वाट्सप् द्वारा सूचितम् आसीत्। ददातु विजय जी। एतानि पद्यानि मया मणिहारबन्धः इति कस्मिन् केनचित् बन्धेन निबद्धानि सन्ति। सर्वाणि अपि पद्यानि कृष्णविषयकानि सन्ति। दश पद्यानि आहत्य मया रचितानि सन्ति, तेषां प्रस्तुतिम् अहम् इदानीं करिष्यामि। मणिहारबन्धे तावत् अनुष्टुप् छन्दसि पद्यं रच्यते। अनुष्टुवि प्रतिपादं द्वितीय अक्षरं चतुर्थ अक्षरं षष्ठ अक्षरञ्च समानं भवति, तदानीं मणिहारबन्धस्य रचना भवति इति कारणतः सः मणिहारबन्धः इति उच्यते। मदीयेषु पद्येषु चत्वारिंशत् पादाः सन्ति आहत्य, तत्र अन्तिमपादः समानरूपेण रचितः। एवं नवसु श्लोकेषु अपि त्रयोपि अन्ये पादाः, तत्र प्रथम अक्षरं द्वितीय अक्षरं चतुर्थ अक्षरं षष्ठञ्च अक्षरं समानं वर्तते। धन्यवादः। इदानीम् अहं शेर् कर्तुं शक्नोमि। श्रीपं गोपनृपं भजे इति शीर्षकं मया दत्तम्। कृष्णः श्रीपः इत्युक्ते लक्ष्म्याः पतिः, अतः श्रीपः, तथैव गोपनृपः सः गोपजनान् पाति इति कारणतः तम् अहं भजे इति। सः कीदृशः इति एकैक पद्ये अस्ति। लोकलोकन कर्तव्यात् द्वापरे पदपद्मकं यः कृत्वा कृतकृत्यस्तं श्रीपं गोपनृपं भजे इति प्रथमं पद्यम्। अत्र लोकलोकनं, लोकनं नाम पालनं, पालनस्य कर्तव्यात् द्वापरयुगे यः भूमिम् आगतः तं कृष्णम् अहं भजे वन्दे इति प्रथमपद्यस्य आशयः। अत्र बन्धं भवन्तः द्रष्टुं शक्नुवन्ति। वामपार्श्वे अत्र क इति कीलक अक्षरम् अस्ति। एवं पठनीयं लोक लोकन कर्तव्यात् द्वाप, अत्र प इत्येव पुनः पुनः आवृत्तिः भवति, द्वापरे पदपद्मकम् इत्यादिकं। द्वितीयं पद्यम् इदमस्ति, शैशवे शत्रुशक्तीनां मारणं रणरङ्गके व्यधत्त धर्मधर्तातं श्रीपं गोपनृपं भजे। शैशवे एव शत्रुशक्तीनां, शकटासुरः स्यात् पूतना स्यात् तादृशानां नाशनं कृतवान्, मारणं कृतवान् रणरङ्गके, तत्र र इति कीलकं स्वीकृतं द्वितीयपारे। एवं व्यधत्त कृतवान् धर्म
धर्मधर्ता धर्मं धर्तुं तथा कृतवान् तादृशं श्रीपं गोपनृपं भजे इति। तृतीयं पद्यं संहृत्य हृत्सुहृद्भावात् क्षीरञ्च रसरञ्जितं रेजे व्रजे रेजेब्धिजेशस्तं श्रीपं गोपनृपं भजे इति। संहृत्य हृत् सर्वेषां हृदयं चोरितवान् भगवान् कृष्णः कथं सुहृद्भावात् सर्वेषां सुहृत् सः आसीत् इति। तथैव क्षीरञ्च रसरञ्जितं रसयुक्तं क्षीरं दधि क्षीराद् यद्यज्जायते तत्सर्वं चोरितवान् तदपि संहृत्य व्रजे व्रजनामकस्थले रेजे रराज तदेव रेजे इति आत्मनेपदी रेजे अब्धिजेशः अब्धिजा इत्युक्ते लक्ष्मीः तस्याः ईशः अब्धिजेशः तं श्रीपं गोपनृपं भजे इति। अग्रिमपद्यं गिरिधारी हरिस्त्राता कुनाग नाशनाधितः लीलाकुलाकुलांगस्तं श्रीपं गोपनृपं भजे। गिरिधारी अस्ति जानीमः हरिः सः त्राता अस्ति अस्माकं एवं कुनाग नाशनाधितः कुनागस्य नाशनं कृतवान् सर्पस्य नाशनं कृतवान् इति कारणतः कुनाग नाशनाधितः एवं लीलाकुला आकुलांगः लीलाकुलया आकुलांगः तस्य अंगम् आकुलमस्ति लीलाभिः इति लीलाकुलाकुलांगः तं श्रीपं गोपनृपं भजे इति। अग्रिमं यशोदेशो यशोदायाः यो राधा रागराट् प्रभुः स नन्दनन्दनस्तं हि श्रीपं गोपनृपं भजे। यशोदायाः यशोदेशः नो चेत् यशोदायाः यशः न अभविष्यत् यशोदा का इति वयं ज्ञातुमेव न अशक्ष्याम तादृशस्थितिः कृष्णकारणतः यशोदा प्रसिद्धा अस्ति अतः यशोदेशः यशोदायाः। यो राधा रागराट् राधायाः रागस्य राट् राजा अस्ति एषः कृष्णः प्रभुः सः स नन्दनन्दनः नन्दस्य आनन्दकरः तं श्रीपं गोपनृपं भजे इति। कंसध्वंसन सत्कार्य धीर क्रूर वरप्रदः अत्र कंसध्वंसन सत्कार्य धीः कंसध्वंसनं कृतवान् तथैव सः सत्कार्य धीः अस्ति सत्कार्याणि कर्तुं तस्य इच्छा अस्ति मनः अस्ति। धीः अक्रूर वरप्रदः इति अक्रूरः यः आसीत् कंसस्य राज्ये तस्य कृते वरं दत्तवान् सः एव कृष्णं पाठितवान् एवं कंसं हन्तुम् अतः धीः अक्रूर वरप्रदः अत्र यद्यपि आ इति अस्ति तथापि सन्धिकारणतः रा इति कीलकाक्षरं द्वितीयपादे मध्ये अत्र अस्ति तद् तथैव अस्ति धीरक्रूरवरप्रदः इत्यत्र। एवं सतां पातावतारित्वम् अवतारितं सतां पाता पाता इत्यस्य रक्षकः इत्यर्थः सतां रक्षकः अवतारी सः तं श्रीपं गोपनृपं भजे इति। अग्रे क्रूरान् घ्रोरान् जरासन्धान् अरीन् जरासन्धाधीनरीन् अहनद् धिया यः सदा सत्सु सश्रीहितं श्रीपं गोपनृपं भजे। क्रूरान् घोरान् जरासन्धादीन् अरीन् जरासन्धः वा भवतु मुचुकुन्दः वा भवतु तेषां कथां पठामः चेत् ज्ञायते केवलं शक्त्या न धिया बुद्धिशक्त्या तं मारितवान् तान् मारितवान् अतः क्रूरान् घोरान् जरासन्धादीन् अहनत् धिया यः सदा सत्सु सश्रीः सत्सु ये सज्जनाः सन्ति तेषु सच्छ्रीः सत्श्रीः उत्तमसम्पदं ददाति अत्र सच्छ्रीः इत्यत्र सच्छ्री कः इति रूपं तु स्वार्थे कप् क्रियते चेत् भवति कप् नित्यं नास्ति यथा प्राप्तनदी कः इत्यादिकम् अस्ति तथा नास्ति सच्छ्री कः इत्यत्र तत्र नदृतश्च इत्यनेन नदीसंज्ञा एतस्य नास्ति इत्यनेन समासान्तः का प्रत्ययः न भवति कदाचित् स्वार्थे का प्रत्ययः भवेत् ततः सच्छ्रीः इति रूपमपि साधु सच्छ्रीकस्तं सच्छ्रीः तं श्रीपं गोपनृपं भजे इति। अग्रिमं रमा भामा च माधुर्य युते एते वृते पुनः येनाङ्गना सनाथाः तं श्रीपं गोपनृपं भजे। रमा इत्युक्ते लक्ष्मीः सा पुनः भामा सत्यभामा च माधुर्ययुते एते वृते अत्रापि युते एते इत्यत्र प्रगृह्य संज्ञा आगच्छति इति कारणतः सन्धिः न भवति युते एते वृते पुनः येन अङ्गनाः सनाथाः नरकासुरस्य बन्धने याः अङ्गनाः आसन् ताः सनाथाः अभवन् कृष्णकारणतः इति येन अङ्गनाः सनाथाः
तं श्रीपं गोपनृपं भजे इति एवं सुदाम नेदात मुदा सख्ये यो भयं भयभंजकः सुभद्रां भद्रभर्तेतं भद्रभर्त्रेतं श्रीपं गोपनृपं भजे सुदामा कृष्णस्य मित्रं तस्मै अभयं अदात् तथैव सुभद्रां भद्रभर्त्रे इत्युक्ते भद्र मंगलकरः इत्यर्थः मंगलकरः भर्ता अर्जुनः अर्जुनाय सः अदात् तादृशं श्रीपं गोपनृपं भजे इति अन्तिमं पद्यं गीता माता सहायेन प्रदिष्टा दिव्य दिक्प्रदा सदेष्टं देवदेवं तं श्रीपं गोपनृपं भजे गीता अस्माकं सर्वेषां मातृस्वरूपिणी सा सतां येन प्रदिष्टा अत्र सतायेन इत्यर्थः यकारस्य द्वित्वं कृतं तत्र एकः यकारः अनुनासिकयुक्तः तद् लेखितुम् अहं न शक्तवान् अत्र यन्त्रे तस्य विकल्पेन अनुनासिकयकारः विसर्गस्य आदेशः भवति तदानीं ता इति कीलकाक्षरं तथैव तिष्ठति इति कारणतः तथा कृतं गीता माता सतान्येन प्रदिष्टा दिव्यदिक्प्रदा तादृशी दिव्यदिक्प्रदा गीता प्रदिष्टा दत्ता सदेष्टं देवदेवं तं सदापि इष्टं इष्टः अस्ति मम देवदेवः तं श्रीपं गोपनृपं भजे इति एतानि पद्यानि मया रचितानि अत्र चित्रबन्धः अतः रसः कदाचित् न स्यात् परन्तु शब्देषु यत् सौन्दर्यमस्ति तदेव द्रष्टव्यं तदेव सरदेषु निवेदनं पद्यानि तु मया रचितानि मणिहारबन्धस्य चित्रं रचयित्वा दत्तवती कीर्ति अडिगा भगिनी एवं मध्ये स्थापितानि कृष्णस्य चित्राणि गूगल् द्वारा स्वीकृतानि सर्वेभ्यः अत्र अवसरं कल्पितवद्भ्यः धन्यवादाः उत्तमं काव्यम् इदानीं डाक्टर् प्रकाशचन्द्र पन्तमहोदयः इदानीम् उपस्थिताः सन्ति वा मध्ये सर्वम् एवं एतादृशान् कवीन् प्रस्तौति इदानीम् अस्माभिः दृष्टं चित्रकाव्यं कियत् सुन्दरं काव्यम् आस्वादितम् इयम् अस्याः काव्यकल्लोलिन्याः अयं गुणः यत् कविरत्नान् अन्विष्य अत्र प्रकटयति कवि माध्यमेन अपूर्वं काव्यं प्रस्तौति देशस्य पुरः इयं काव्यकल्लोलिनी कथं किं कस्य कस्य शब्दस्य प्रयोगः क्व क्व भवति सम्यक् इयं वेत्ति सम्यक् प्रयोगं कुरुते इयं वाराणस्यां शिव शिव पदम राम रामेत्य योध्या मध्ये नारायण इति पदम तीर्थराजे प्रयागे यत् कल्लोलः प्रभवति प्रबदति मुहु कृष्ण कृष्णं व्रजेस्मिन् भक्तिं भुक्तिं दिशतु सततम् काव्यकल्लोलिनीयम् इयं काव्यकल्लोलिनी अस्य कल्लोलः कुत्र कुत्र किं किं वदति इति पद्येन एकेन प्रस्तुतम् इदानीं कविरूपेण समुपस्थिताः वर्तन्ते डाक्टर् धनञ्जय मिश्र महोदयाः इमे सन्ति इमे प्राचार्याः सन्ति श्री माता वैष्णोदेवी स्नातक गुरुकुलं जम्मू काश्मीरे एतेषां स्वागतं तथा च भवन्तम् अत्र आकारयामि पद्येन एकेन यत् काव्यामृतमाधुरी बलवती विद्वन् मनः कर्षणी
छन्दोभि सहिताथवा विरहिता हिंद्याम तथा संस्कृते इमे हिंद्याम अपि लिखन्ति छंदो विसहिता अथवा विरहिता हिंद्याम तथा संस्कृते तम प्राचार्य वरम सुकंठमहितम वाग्देवता राधकम मिश्रम मित्रमणिम धनंजयमहम संप्रार्थये सादरम। मित्राणि डॉक्टर धनंजय मिश्र महोदय सादरम प्रार्थ्यन्ते काव्य पाठाय। संति वा धनंजय जी अरविंद तिवारी महोदय अत्र वर्तन्ते। अरविंद तिवारी महोदय अत्र वर्तन्ते। आम आम मित्रवर अहम अस्मि। भवन्तम अग्रजम सादरम आकारयामि। यतो हि आजी काव्य यतो हि डॉक्टर प्रकाश चंद्र पंत इमे हरिद्वारतः आहूता आसन किंतु न जाने कथम इमे न समागतवन्तः तथा च धनंजय मिश्र महोदय अपि नागतवन्तः। अस्तु किंचित एक निमेषात्मक कालः दीयताम्। सद्यः एव आगतोऽस्मि। हाँ भविष्यति। सादरं कुलपति महोदयं प्रणमामि। अन्यान् सर्वान् अपि सुहृदः सुकवींश्च नमन। काव्यपाठम् अहं प्रारभे। पुष्पाभिलाषः इति शीर्षकेण रचितमिदं वर्तते। चित्त्वा सुखं दलय मां निजपादयुग्मैः पुष्पं किं ब्रवीति। प्रायशः एवं भवति यत् नेत्रीणां ग्रीवासु मालारूपेण पुष्पाणां तत्र निक्षेपः क्रियते। अनेन कर्मणा पुष्पं खिन्नमिव तत् एतद् ब्रवीति। चित्त्वा सुखं गलयमानं निजपादयुग्मैः ध्वनि कथम पुनः पुनः मम ध्वनि सम्यक गच्छति वा। जी जी सम्यक आया। अच्छा प्रतिध्वनि ध्वनिरिव पीडयति अतैव अहं प्रतिध्वनि आगच्छति। अन्ये
निशब्दता करणीया म्यूट सर्वे म्यूट कुर्वन्तु केचन अनम्यूट दृश्यन्ते आम संचालक महोदय म्यूट करोतु पुनः पुनः आयाति वा अत्येव एवं डॉक्टर हरिप्रसाद सिंह अपि म्यूट करोतु श्रीनाथ जी एवं हरिप्रसाद जी द्वयोः म्यूट म्यूटता अपेक्षिता अस्ति अहम् शशिकान्तः साधारण प्रणमामि गुरुचरणान् हा परन्तु म्यूट करोतु इदानीं शशिकांत जी म्यूट करो तो हेलो शशिकांत महोदय म्यूट करो तो हरिप्रसाद सिंह महोदय म्यूट करो तो एवं श्रीनाथधर द्विवेदी सह कृतवान् इदानीं आरभताम् मधुना गृहनालिकायां पुष्पाभिलाषः व्यर्थं न पातय कवे पदलोलुपेषु संप्रार्थये शृणु हृदा सुममद्य सत्यम् संप्रार्थये शृणु हृदा सुममद्य सत्यम् दुर्गन्धराशिरहः बहुचास्ति देहे नेत्रीणां विषये इति प्रोक्तं वर्तते दुर्गन्धराशिरहः बहुचास्ति देहे यस्यास्य तस्य जननायक जस्य चास्ये किं मां निपातयसिः पतिते जनेऽस्मिन् किं मां निपातयसिः पतिते जनेऽस्मिन् आहंत पुष्पमचिरं वदमित्र सत्यं मत्सौरभं न सहते खलनायकस्य मत्सौरभं न सहते खलनायकस्य दुर्गन्धमद्य वदतो विशदायकस्य मां कोमलं कमलपुष्पमये सहर्षम् मां कोमलं कमलपुष्पमये सहर्षम् आहन्त किं क्षिपसि हे वद मित्र तस्मिन् सौख्यं ममास्ति बहुकण्टकवृन्दमध्ये सौख्यं ममास्ति बहुकण्टकवृन्दमध्ये चोद्यान एव न नरे किल पाटलस्य यो देश भक्तिरहितः पदलोलुपोयम् यो देश भक्तिरहितः पदलोलुपोयम् तस्मिन् कथं क्षिपसि मां वद मित्र सत्यम् यो भारतीय वसुधां निजसेवनेन यो भारतीय वसुधां निजसेवनेन सिञ्चत्यहो श्रमकणेन विहाय निद्रां तस्मिन् सदा क्षिपसि मां कुसुमं प्रफुल्लं आहंत किं न सततं वद मित्र सत्यं पुष्पाभिलाषमिति हे कवयः स्वकाव्ये निर्वर्णयन्तु मुखरा मुनिनो यथेच्छं कस्मिन् निपातयितुमेव सुमं स्वकीयं वाञ्छन्ति चात्र हृदये न वदन्तु सत्यं एकम् अपरमपि तत् श्रावयिष्यामि यथा पूर्वं श्रीराम मन्दिरस्य विषये चर्चा भवति स्म तदानीं मया रामाष्टकम् एकं रचितम् आसीत् मन्ये तत् फलमेव इदानीं श्रीराममन्दिरदर्शनं भवति भविष्यति च वृष्टिर्भविष्यति पतिष्यति नो वितानं यस्मिन् दिने भगवान् श्रीरामः वितानमध्ये विराजमानः आसीत् तदानीन्तमम् एतत् सर्वं वर्तते वृष्टिर्भविष्यति पतिष्यति नो वितानं
सर्वं जलं शिरसि चाद्य पतिष्यतीव चिन्ता आसीत् इत्थं विचिन्त्य रघुनन्दन नेत्रवास्तं सीता प्रमार्जयति भूपवधू प्रयातम् व्यग्रो लवः स्वजननीं जनकं समीक्ष्य व्यग्रो लवः स्वजननीं जनकं समीक्ष्य रोषान्ननः कुशमयं वदतीव वीरः किन्तु प्रशान्तमनसा तनयौ कराभ्यां रामस्तु धीरपुरुषः किल कर्षतीव सीता स्वदेवरवरं बहुदह्यमानं सीता स्वदेवरवरं बहुदह्यमानं नो वीक्षते धृतशरं निजबन्धुदुःखैः जीर्णाञ्चलेन सलिलैर्ननु रक्षयन्ति पुत्रान् विनिन्दति मुहुर्नवलोकतन्त्रम् लंका विनाशकुशलः पवनात्मजश्च लंका विनाशकुशलः पवनात्मजश्च रामाननं जनकजाननमेष पश्यन् कृष्णं गदां रघुवरानुमतिं स लब्धुं नीलाम्बुजस्य नयनेन निवार्यते ह रामो विभावयति वक्तिवचो नरेन्द्रो नो राज्य मध्य मम वर्तत एव चात्र नो शासकोऽस्मि नव भारत संविधाने भाग्ये गृहं न लिखितं विधिना स्मदीयम् किन्तु इदानीं तु सर्वम् आगतमेव पद्यत्रयमेव अवशिष्यते बाल्ये सुखं त्वधिगतं वनवासभूमिः बाल्ये सुखं त्वधिगतं वनवासभूमिः प्राप्ता प्रिये सविनयं निज पितृदत्ता अस्मद्गतं निखिल यौवनमेव स्थिते वार्धक्यमेति वनरूपवितानगेहि मन्ये पिता कलियुगे वरदानयुग्मं मन्ये पिता कलियुगे वरदानयुग्मं दत्त्वा गतः सुरपुरीं तदहो वयं च राज्येऽपि हन्त वनवास सुखाब्धिमग्नः वृष्ट्या जलेन दिवसानतिवाह्ययामः अस्तु प्रजा स्मरति शासकवर्य एषः प्रायः समर्च्यति हृदा मम राम नाम वर्षत्रये निजगृहं ननु दास्यतीव आशास्ति तत्र सबला मम केवलैषा एवमेव अग्रे अन्येऽपि कवयः भवन्तः सर्वे श्रावयन्ति नमो नमः प्रार्थनाम् अङ्गीकृत्य यतोहि अनुपस्थितौ वर्तेते डाक्टर् प्रकाशचन्द्र पन्त धनञ्जय मिश्रौ कवि अनुपस्थितौ वर्तेते अहम् इयं काव्यकल्लोलिनी भारतीयं यशः विदेशेषु तनोति तथा च तेन लुब्धाः वैदेशिकाः ततः अत्र आगत्य काव्यकल्लोलिनीं सेवन्ते इति आशयकं पद्यमेकं वदामि कल्लोलिन्या सरसकविता पुष्पगन्धानुविद्धो वायुर्देशान्तरमपि यशो भारतीयं तनोति कल्लोलिन्या सरसकविता पुष्पगन्धानुविद्धः वायुर्देशान्तरमपि यशो भारतीयं तनोति श्रद्धाबद्धा कतिचिदधुना तेऽपि वैदेशिकाश्च आसेवन्ते मधुरमधुरां काव्यकल्लोलिनीं स्वाम् इयं पुनश्च काव्यकल्लोलिनी कीदृशी यत्कल्लोले सहृदय जना सुन्दरं काव्यजातं येषां यथा मतिः ते अत्र काव्यकल्लोलिनां काव्यकल्लोलिन्यां तत्तत् वस्तु प्राप्नुवन्ति यत्कल्लोले सहृदय जना
सुंदरम काव्य जातम अन्ने वैयाकरण सुधियः साधु शब्दे निशणा योधा ग्रण्यो हर हर महादेव शब्दं ब्रुवाणा पौनः पुण्यं मुदित मनसा यान्ति कार्यं विधातुम्। यदि अध्यक्ष वर्याणाम अनुमति स्यात् तर्हि एकाम् अहमपि गलज्जलिकां प्रस्तोतुम् इच्छामि। अवश्यम् प्रथमे अवश्यम् जी प्रथमे कल्लोले इयं स्पष्टतया प्रस्तुता नासीत्। बाधते चेतः इति शीर्षकम् अधिकृत्य एषा गलज्जलिका वर्तते। यदा कश्चित् निर्धनः छात्रः प्रवेशपरीक्षायां अंकाधिक्येपि धनाभावात् प्रवेशार्थं तत्र अनर्हः भवति, अतः तं छात्रं वीक्ष्य सः छात्रः मनः बाधते तथा च क्रुद्ध सर्पाणां समाधानं तु अहं जाने, किन्तु प्रेमणा मम व्रणे त्वया या भूतकृतिः क्रियते तया भूतकृत्या अहं बाधितो भवामि। प्रकृत्या द्विरेफाः काष्ठभेदे निपुणाः भवन्ति, किन्तु सुमानां घातिनी मृद्वीकुनीतिः या भवति सा नीतिः भ्रमरान् बाधते इति अहं विषयम् अधिकृत्य वदामि। प्रवेशार्थं महोद्योग प्रदे संस्थान के चेयः प्रवेशार्थं महोद्योग प्रदे संस्थान के चेयः महाशुल्के समर्थो निर्धनोऽसौ बाधते चेतः। असौ एतादृशः छात्रः महाशुल्के असमर्थः सः छात्रः चेतः बाधते। महाशुल्के समर्थो निर्धनोऽसौ बाधते चेतः समाधानं भयानां क्रुद्धसर्पेभ्यस्त्वहं जाने समाधानं भयानां क्रुद्धसर्पेभ्यस्त्वहं जाने व्रणेऽस्मिन् भूत्कृतिः प्रेम्णा व्रणेऽस्मिन् भूत्कृतिः प्रेम्णः तवेयं बाधते चेतः। प्रकृत्या काष्ठभेदेत्र द्विरेफाणां च नैपुण्यम् प्रकृत्या काष्ठभेदेत्र द्विरेफाणां च नैपुण्यम् सुमानां घातिनी मृद्वी सुमानां घातिनी मृद्वी कुनीतिर् बाधते चेतः। भीष्मः रणे साक्षात् पुण्डरीकाक्षात् युद्धे न विभेति, किन्तु किं पुरुष किं पुरुषैः प्रचण्डं युद्धं मनः बाधते। रणे भीतिर्मना भीष्मे
रणे भीतिर्मना भीष्मेन साक्षात् पुण्डरीकाक्षात् रणे भीतिर्मना भीष्मेन साक्षात् पुण्डरीकाक्षात् परम् किं पूरुषैर्युद्धं प्रचण्डम् बाधते चेतः परं किं पूरुषैर्युद्धं प्रचण्डं बाधते चेतः ते कौलुषं कौलिसं वचः से मर्मान्त पीडादायकम् अपि किन्तु रसस्पृष्टा ऐच्छवी वाणी मनः बाधते वचस्ते कौलिशं मर्मान्त पीडा दायकं सेहे वचस्ते कौलिशं मर्मान्त पीडा दायकं सेहे रसस्पृष्टैच्छवी वाणी रसस्पृष्टैच्छवी वाणी त्वदीया बाधते चेतः छन्दो विहीनं काव्यजातं कर्कशम् अपि वरम् किन्तु कुरंगेभ्यः या व्याध गीतिका भवति सा गीतिका चेतः बाधते वरं छन्दो विहीनं काव्यजातं कर्कशं लोके वरं छन्दो विहीनं काव्यजातं कर्कशं लोके कुरंगेभ्यो रसार्द्राव्याधगीतिर् बाधते चेतः कुरंगेभ्यो रसार्द्राव्याधगीतिर् बाधते चेतः अंतिमं तरंग तरंग व्याकुलायाः नद्याः प्राण रक्षा भवितुम अरहति किंतु यदि गृहं जीर्णं स्यात् अथ च नभः मेघान्वितं स्यात् तर्हि मनः बाधते तरंग व्याकुलाया निम्नगाया प्राण रक्षा स्यात् तरंग व्याकुलाया निम्नगाया प्राण रक्षा स्यात् गृहं जीर्णं नभो मेघान्वितं मे बाधते चेतः गृहं जीर्णं नभो मेघान्वितं मे बाधते चेतः उरंगेभ्यो रसार्द्राव्याधगीतिर् बाधते चेतः परं किं पूरुषैर्युद्धं प्रचण्डं बाधते चेतः बहु सुन्दरम् इदानीम् अहं स्वीयं गुरुवरं आशीर्वादार्थं सम्पूर्णानन्द संस्कृत विश्वविद्यालयस्य कुलपतिवरं श्रीमन्तं प्रोफेसर राजाराम शुक्लमहोदयं सादरम् आकारयामि आशीर्वादप्रदानाय श्रीमन्तः गुरवः सादरं प्रार्थ्यन्ते नमस्कारः भवतां सर्वेषां प्रतिध्वनिः यथा न स्यात् तथा
एवं सदा प्रभद्भक्त मिलिंद वृंद प्रमोद नंद चरणारविंदा परावलंबा शरणागतानां बिंबाधरा सावतु शारदांबा बिंबाधरा सावतु शारदांबा। सर्वादो सर्वविद्याधिष्ठात्रीं भगवतीं शारदांबां प्रणमामि। अत्र उपस्थितान् श्रद्धेयान् आचार्यान् रामचंद्र भट्ट महोदयान् मन्येते प्रयाणे सन्ति इति भावयामि, तान् सादरं प्रणमामि। ये चात्र युवानः कवयः कल्लोलिल्याम् अस्यां स्नातुं समुपस्थिताः, अवगाहनार्थं समुपस्थिताः तेषां सर्वेषामपि यथायोग्यम् अभिनन्दनं विधाय कानिचित् वचांस्यत्र वक्तुमिच्छामि। अस्याः काल्लोलिन्याः आरम्भस्य इदमेव उद्देश्यं यत् युवानः कवयः भारतस्य किं विश्वस्यापि यस्मिन्नपि कोणे यस्मिन् कस्मिन्नपि कोणे विराजमानाः सन्ति तेषां सर्वेषामपि समवायः कश्चन स्यात्, काचन चमूः निर्मिता स्यात्, यन्माध्यमेन भारतीयसंस्कृतेः प्रचारः प्रसारश्च आविश्वं स्यात्, तस्य ध्वजः दोधूयमानः स्यात् आविश्वम् इति काञ्चन भावनाम् अङ्गीकृत्य भावनां मनसिकृत्य अस्माभिः एषा कल्लोलिनी समारब्धा अस्ति। यूनां कविवराणाम् अत्र उत्साहं दृष्ट्वा तेषां प्रतिभां दृष्ट्वा इदानीं निश्चप्रचं वक्तुं शक्नुमः यत् अस्माकं उद्देश्यम् अचिरेणैव पूर्तिमेष्यति। बह्व्यः अत्यन्तम् उत्कृष्टाः कविताः अद्य श्रुताः। योगिता भगिनी बहु सम्यक्तया बहु प्रौढं काव्यं प्रस्तुतवती, अत्यन्तं रमणीया प्रस्तुतिः आसीत्। इतोप्यग्रे तस्याः उत्तरोत्तरं काव्यसर्जने नैपुण्यं भवतु इति भगवतीं शारदाम्बां प्रार्थये। एवमेव हेब्बार् महोदयः अपि तथैव चित्ररचनया अस्मान् आह्लादयत्। यद्यपि चित्रकाव्यविषये श्रूयते यत् इदम् अनुत्तमं काव्यं भवति, शब्दचित्रं वा अर्थचित्रं वा भवेत् अवरं काव्यम् इति उच्यते, परन्तु सहृदयहृदयावर्जकम् अवश्यम् इदं भवति। कदाचित् अस्माभिः लिखितमपि न चित्रचित्रीकृतचारुचातुरी चमत्कृतिस्सत्कवितां समर्चति, न चित्रचित्रीकृतचारुचातुरी चमत्कृतिः सत्कवितां समर्चति, विपश्चितश्चित्रविधावपश्चिमा नवस्तुतः काव्यकलामुपासते, विपश्चितश्चित्रविधावपश्चिमा नवस्तुतः काव्यकलामुपासते। परन्तु एतत् एकतः अस्तु, परन्तु चित्रकाव्यरचनायां यत् प्रागल्भ्यं भवति तत् अनितरसाधारणं भवति। अद्य हेब्बार् महोदयस्य यत् चित्रबन्धः अस्माभिः दृष्टः, वस्तुतः अद्यत्वेपि एतादृश्यः रचनाः जायन्ते इति मोमोत्य अस्माकं चित्तम्। यतोहि प्रायशः एषु दिवसेषु यानि काव्यानि अस्माभिः मञ्चतः वा इतस्ततः वा श्रूयन्ते पठ्यन्ते तत्र काव्यत्वमेव नास्ति,
उत्तमत्वं मध्यमत्वं मध्यमत्वं वा तत्तु तस्य चिन्तैव नास्ति परन्तु काव्यत्वमेव प्रायः नावलोक्यते हठात् आकृष्टानां कतिपय पदानां रचनमेव तत्र दृश्यते कवित्व प्रशंस आत्म प्रशंसार्थम अथवा अहम कविरस्मि इति बोधयितुं केचन कविं मन्याः आत्मनः ख्यातिं प्रकटयन्ति तादृश युगे एतादृशी रचना हेब्बार महोदयस्य अस्माभिः श्रुतः प्रसीदाः भगवान् बहुत विश्वेश्वरः तस्य विशिष्टम् अनुग्रहं विदध्यात् इति प्रार्थये एवमेव अरविंद तिवारी महोदयस्यापि उत्कृष्टं काव्यमस्ति बहु सम्यक्तया यद्यपि पूर्वसूचना नासीत् तथापि तेन महोदयेन अत्यन्तं गभीरा रचना श्राविता इतोप्यग्रे परिष्कारः परिष्कारं विधाय आगामिनिषु गोष्ठीषु सः स्वीयं काव्यजातं प्रस्तोष्यति इति अवश्यं भावयामि एवं प्रथम कवि रूपेण अत्र सौभस्थः प्रायः उत्तराखंड हेमचंद्र बेलवाल हेमचंद्र महोदयः तस्यापि काव्यम् उत्तमम् आसीत् प्रथमवारं श्रोतुम् अवसरः प्राप्तः इतोपि परिष्कृतिं विधाय आगामिनिषु गोष्ठीषु तस्य काव्यरचनां वयं श्रोष्यामः इदं तु अवश्यं मनसि ध्यातव्यं यत् विशेषतः युवकविभिः यदापि रचना क्रियते तदा स्वयं द्वित्रिवारं चतुर्वारं पञ्चवारं वा तस्याः रचनायाः आवर्तिः अवश्यं स्वयं करणीया क्वचित् दोषाः भवन्ति क्वचित् भाव परिवर्तनम् अपेक्षितं स्यात् क्वचित् शब्दानां चयने अनवधानता भवति कदाचित् एवं द्वितीय तृतीयावृत्तौ एवं प्रतिभाति यत् अस्य स्थाने अयं शब्दः उपयुज्यते चेत् इतोपि हृद्यता आगच्छेत् तदर्थम् अवश्यं पञ्चवारं आत्मालोचनवत् आत्मरचनालोचनमपि करणीयम् कदाचित् मित्रैः सह अपि विनिमयः करणीयः कदाचित् आचार्यैः सह अपि चर्चा करणीया तेन आरम्भे तत्र परिष्कारः अवश्यं भविष्यति भवन्तः युवानस्सन्ति इतोपि बहु समयः बहु अवसराः सन्ति भवतां कृते बहवः अवसरास्सन्ति तेषां लाभः अवसराणां लाभः भवद्भिः ग्राह्यः वयम् अत्यन्तं चिन्तयामः अद्य गजलिकापि अस्माभिः संयोजकस्य श्रुता उत्तमा अर्चना सः तु प्रतिगोष्ठी रचनया अस्मान् प्रीणयति सर्वं मङ्गलम् इव पश्यामः सर्वाः अपि रचनाः उत्तमोत्तमाः अद्य तु अहं किमपि श्रावयितुं नेच्छामि आगामिषु गोष्ठीषु अवश्यं काव्यरचनां श्रावयिष्यामि परश्वः नाम द्वितीयदिनाङ्के अस्माकं दीक्षान्तमहोत्सवः अस्ति तदर्थं व्यापृतिः अस्ति व्यग्रता अस्ति अतः मनः तत्र अस्ति हृद् अत्र अस्ति बुद्धिस्तत्र गता हृदयं तु अत्र अस्ति अतः हृदयस्य शृणोमि हृदयस्य श्रुत्वा अत्र उपस्थितोऽस्मि मम इदं प्रीतिकरं भवति अतः प्रीतिकरे वस्तुनि सर्वदा प्रवृत्तिर्जायते इदानीं सम्मुखं शशिकांत तिवारी अपि दृश्यते तस्य अभिनन्दनम् एकवारं पुनः काव्यं श्रावयिष्यति सः इदमिदानीं तस्य हरियाणाप्रदेशे नियुक्तिः जाता इति श्रुतम् अस्माभिः अस्माकं परिवारस्य कश्चन नाम कल्लोलिनीपरिवारस्य कश्चन जनः कस्मिंश्चित् उत्तमे पदे नियुक्तः इति अस्माकं प्रीतिः विषयः अयम् एवमेव अन्येपि अस्माकं परिवारस्याः तत्र तत्र भारतस्य प्रतिकोणं विराजमानाः इमां कल्लोलिनीं विभूषयन्तः वर्तन्ताम् इति भगवतः निकटे प्रार्थयामि एवम् अत्रैव स्वीयां वाचम् उपसंहरामि नमस्करोमि।
इदं तु पुनः प्रति प्रतिगोष्ठिवत् इदं पुनः वक्तुम् इच्छामि यत् सर्वेऽपि कवयः यैः पूर्वं भागाः गृहीतः ये च प्रतीक्षमाणाः सन्ति उत्तरत्र कल्लोलेषु भागं गृहीतुं ते सर्वेऽपि अत्र समवेताः भवन्तु। अयं कश्चन मञ्चः विनिमयस्य कृते भवन्तः अन्येषां श्रुत्वा अपि बहु ज्ञातुं शक्नुवन्ति, बहु अभ्यासः कर्तुं शक्यते। अन्येपि भवदीयां रचनां श्रुत्वा बहु ग्रहीतुं शक्नुवन्ति इति तदर्थमेव अस्य सर्वस्मिन् प्रतिकल्लोलं भवताम् उपस्थितिः अस्माभिः अपेक्षिता अस्ति। काव्यपाठप्रस्तुत्यनन्तरं यथा कालं भवन्तः स्वीयां रचनां संयोजकस्य कृते प्रेषयन्तु। वयं वर्षान्ते एकं सङ्कलनं कल्लोलानां सङ्कलनं प्रकाशयिष्यामः। स्वीय परिचयपुरस्सरं भवन्तः काव्यस्य काव्यम् अपि प्रेषयन्तु। अत्र प्रस्तुतम् अप्रस्तुतं वा यत्किमपि भवतां प्रतिनिधिभूतं काव्यमस्ति तत् अत्र प्रेषयन्तु इत्यपि एकं प्रार्थनम् अस्ति, निवेदनमस्ति। नमस्कारः। अस्माकं गुरवः अत्र हृदयेन उपस्थिताः सन्ति, अतः अत एव वयम् अपि अत्र हृदयेन भवामः, हृदयेन भवन्तं प्रणमामः। एकं निवेदनं मम वर्तते, आगामिन्यां गोष्ठ्यां वयं सन्नद्धाः भविष्यामः। यदि कश्चित् कविः अनुपस्थितो भवति तर्हि तद् स्थाने अस्माकं कवितापाठो भविष्यति इति अवश्यम् अवश्यम्। परन्तु कवेः अनुपस्थितिः अस्माभिः न अपेक्षिता अस्ति, सः प्रष्टव्य तौ अपि प्रष्टव्यौ किमर्थं विना सूचनं विना सूचनां ते तौ अनुपस्थितौ इति। संयोजकः इतः परं तयोः सह ताभ्यां सह सम्पर्कं विधास्यति। एतादृशं नापेक्षितम् अस्माभिः, किञ्चित् आवश्यकं कार्यम् आगतं चेत् पूर्वसूचना अवश्यं दातव्या। जी जी गुरु जी, सत्यं सत्यं। तर्हि इदानीं ये काव्यकल्लोलिनी संरक्षकाः सन्ति, चिरयुवानः कुलपतिचराः स्वामी विवेकानन्द योग विश्वविद्यालयस्य अस्माकं गुरवः सादरं प्रार्थ्यन्ते श्रीरामचन्द्र भट्ट महोदयाः आशीर्वाद प्रदानाय। ओम श्री दक्षिणामूर्तये नमः। अहम् इदानीं मम ग्रामनिकटे अस्मि, जानपदस्थः, जानपद अग्रहारस्थः अहम्। इतः एव श्रावयामि, इत एव भारतमातु पदतले कविता कुसुमं समर्पयामि। यथा पूर्वम् अधिविद्यसूत्रम् अद्य मया प्रस्तूयते। सूत्राणि यानि गुरुकुलप्रकल्पीयानि एकैकशः अहं प्रस्तुवन् अस्मि। दिनेऽस्मिन् पञ्चपद्यानि अधिविद्यसूत्रपराणि प्रस्तूयन्ते भगवतः पादकमले दक्षिणामूर्तेः तथा भारतमातुपदतले। शीलं विशुद्धं जननी प्रभावात् तदा हि चित्तं शुभबिम्बग्राही। बाल्याच्च कौमारपथं प्रविष्टाः प्रविष्टा बाल्याच्च कौमारपथं प्रविष्टा व्यक्तिः समासादित शक्तिरेव। अधिशीलम् अधिचित्तम् अधिप्रज्ञम् अधिप्रतिभम् इति सोपानारोहणक्रमेण अध्यात्मम् तादृशपरां काष्ठां गच्छेदिति विकासमार्गः। बिम्बग्राही इत्यस्य स्थाने बिम्बयोगी इति युक्तं स्यात्। तथैव तथैव छन्दोभङ्गः छन्दोभङ्गः अस्तु। तदा हि चित्तं
शुभबिम्बयोगी बाल्याच्च कौमार पथं प्रविष्टा व्यक्तिः समासादित शक्तिरेव मौद्याच्च क्षेपात बहिरस्तु चित्तम् मौद्याच्च क्षेपात बहिरस्तु चित्तम् नित्यात्म संस्कार बलात् कुशाग्रम् ऐकात्म्य योगात् हनुमद्बलेन तदा भवेत् शास्त्र सुचारुरथ्या ऐकाग्र्य योगात् चित्तम् पंचधा भूमिका रूपेण विभक्तम् मूढ़म् क्षिप्तम् विक्षिप्तम् एकाग्रम् निरुद्धम् योगसूत्रानुसारेण योगभाष्यानुसारेण तदवलम्ब्य तत्पृष्ठभूमौ निबद्धम् इदम् ऐकाग्र्य योगात् हनुमद्बलेन अत्रापि छन्दोभङ्गः भवेद्वा न वा इत्यत्र आचार्याः प्रमाणम् हनुमान् इति प्रयोगः अस्ति मनोस्मदीयं भवतात् विशुद्धं पम्पासरस्तोयमिवास्तु चित्तं रामायणम् आदिकवेः रमणीयं प्रसन्नाम्बु सन्मनुष्य मनो यथा तद्वाक्यं संस्मृत्य पम्पासरस्तोयमिवास्तु चित्तं प्रमाणतः तत्त्वसुबोधयुक्तं शिक्षा स्यात् अधिचित्तवर्गे चतुर्थश्लोकः नवात् नवोन्मेष वशाच्च विद्या नवनवोन्मेषशालिनी प्रज्ञा प्रतिभा तत्पृष्ठभूमौ नवात् नवोन्मेष बलात् च विद्या शिक्षा प्रभावात् धृतिधर्मयुक्ता विकासमाप्नोति गुरोर्गृहन्नः विकासमाप्नोति गुरोर्गृहन्नः इति चतुर्थश्लोकः पञ्चमश्लोकः प्रज्ञोद्भवात् चित्तविकासभावात् विवेकविज्ञानसमुद्भवाच्च अहं तवास्मीति समर्पणाच्च अहं तवास्मीति समर्पणाच्च शिक्षात्मनिष्ठा भवतात् सदा नः अन्तिमश्लोकः प्रज्ञोद्भवात् चित्तविकासभावात् विवेकविज्ञानसमुद्भवाच्च भगवद्गीतायाः शाङ्करं भाष्यम् अत्र मया स्मर्यते विवेकविज्ञानसमुद्भवाच्च अहं तवास्मीति समर्पणाच्च शिक्षा आत्मनिष्ठा भवता सदा नः इत्थम् अधिविद्यसूत्रम् एवमेव द्वादशसूत्री क्रमेण मया सप्रश्रयं प्रस्तूयते अद्य यूनां कवीनां कवयित्रीणाञ्च वाग्धारां काव्यधारां श्रावं मध्ये मार्गं तत्र उपविश्य शृण्वन् अहं प्रवासनिरतः आसम् इदानीं तु अग्रहारसमीपस्थः यथा आचार्यैः उक्तं तथा गुणवत्ता अपेक्षिता काव्येषु वयं तु भारतीयपक्षधराः नियतिकृतनियमरहितां ह्लादयिकमयीम् अनन्यपरतन्त्रां नवरसरुचिरां निर्मितिम् आदधति भारतीयकवेः जयतीवत् दोषरहिता भवेत् गुणयुक्ता च भवेत् तददोषौ शब्दार्थौ
सगुणावदलंकृती पुनःस्वापि इति भामहेन काव्यप्रकाशकार्येण यथा उक्तं तथा अस्माकं काव्यधारा प्रवहतु सर्वेषां भारतीय पक्षधारा भवेव इति दक्षामूर्तिं प्रार्थयन् अत्र विरमामि. सर्वेभ्यो महद्भ्यो नमः. सर्वाभ्यः मातृभ्यश्च. ओम स्वस्ति. गुरुभ्यो नमो नमः. इमे परम युवान है इमे भवन्ति प्रतिकल्लोलम भवताम स्वागतम धन्यवादश्च भवते. इदानीं शांति मंत्रेण शांति मंत्रेण सह आचार्य द्वयाय नमो नमः. ज्ञानेन्द्र जी महाभागाः गोचराः इति विशेषेण वदन्तु. इदानीं वेदविद्भ्यो नमो नमः. शांति मंत्रेण पूर्तिम एति अयम कल्लोलः. ओम सर्वे भवन्तु सुखिनः. सर्वे भद्राणि पश्यन्तु शान्ति भारत माता की जय.